ॐ श्री गणेशाय नमः। अथ श्री देवकृत श्रीलक्ष्मीस्तोत्रम्। क्षमस्व भगवन्त्येव क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवानां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्त्यस्वरूपा त्वं सर्वेषां सर्वरूपिणी रसेश्वर्यद्धिदेवी त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च शिरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रसे रासेश्वरी त्वं च वृन्दावनवने वने कृष्णा प्रिया त्वं भण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वैर्लभे ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यां मतिं सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलावराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीवनं परमेश्वर्ययुक्तं च विद्यावन्तं यशस्विनां। भ्रष्टराज्यो लभेत् राज्यं भ्रष्टश्रीर्लभते श्रेयां हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवन्त्येव क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवानां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्त्यस्वरूपा त्वं सर्वेषां सर्वरूपिणी रसेश्वर्यद्धिदेवी त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च शिरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रसे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णा प्रिया त्वं भण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वैर्लभे ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यां मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलावराम्। अपुत्रो लभते पुत्रां वैष्णवां चिरजीवनां परमेश्वर्ययुक्तं च विद्यावन्तं यशस्विनां। भ्रष्टराज्यो लभेत् राज्यं भ्रष्टश्रीर्लभते श्रेयां हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवन्त्येव क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवानां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्त्यस्वरूपा त्वं सर्वेषां सर्वरूपिणी रसेश्वर्यद्धिदेवी त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च शिरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं रसे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णा प्रिया त्वं भण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वैर्लभे ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यां मति सुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलावराम्। अपुत्रो लभते पुत्रां वैष्णवां चिरजीवनां परमेश्वर्ययुक्तं च विद्यावन्तं यशस्विनां। भ्रष्टराज्यो लभेत्। राज्यं भ्रष्टश्रीर्लभते श्रेयां। हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदाम्। क्षमस्व भगवन्त्येव क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवानां देवपूजिते। त्वया विना जगत्सर्वं मृततुल्यं च निष्फलां। सर्वसम्पत्त्यस्वरूपा त्वं सर्वेषां सर्वरूपिणी। रसेश्वर्यद्धिदेवी त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च शिरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रसे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णाप्रिया त्वं भण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने। कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा। रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वैर्लभे ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं। सुशीलां सुन्दरीं रम्यां मतिं सुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलावराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीवनं। परमेश्वर्ययुक्तं च विद्यावन्तं यशस्विनां। भ्रष्टराज्यो लभेत् राज्यं भ्रष्टश्रीर्लभते श्रेयां। हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवां। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदाम्। क्षमस्व भगवन्त्येव क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते। उपमे सर्वसाध्वीनां देवानां देवपूजिते। त्वया विना जगत्सर्वं मृततुल्यं च निष्फलां। सर्वसम्पत्त्यस्वरूपा त्वं सर्वेषां सर्वरूपिणी। रसेश्वर्यद्धिदेवी त्वं त्वत्कलः सर्वयोषितः। कैलासे पार्वती त्वं च शिरोदे सिन्धुकन्यका। स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती। गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं। रसे रासेश्वरी त्वं च वृन्दावनवने वने। कृष्णाप्रिया त्वं भण्डीरे चन्द्रा चन्दनकानने। विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने। कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च। राजलक्ष्मी राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवताः सर्वा मुनयो मनवस्तथा। रुरुदुर्नर्मवदनः शुष्ककण्ठोष्ठतालुकः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं। यः पठेत् प्रातरुत्थाय स वै सर्वैर्लभे ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुसुतां सतीं। सुशीलां सुन्दरीं रम्यां मति सुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजां कोमलावराम्। अपुत्रो लभते पुत्रं वैष्णवं चिरजीवनं। परमेश्वर्ययुक्तं च विद्यावन्तं यशस्विनां। भ्रष्टराज्यो लभेत् राज्यं भ्रष्टश्रीर्लभते श्रेयां। हतबन्धुर्लभेत् बन्धुं धनभ्रष्टो धनं लभेत्। कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवं। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं। हर्षानन्दकरं शश्वत् धर्ममोक्षसुहृत्प्रदम्।